श्रीमान वेंकटनाथार्य कवितार्केसरी वेदांताचार्यवर्यो मे सन्निधत्तां सदा हृति। नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजांग्रये। तेन यश्चित् अचित् ईश्वर तत्स्वभाव भोगाभवर्गततुपाय गतिरुद्धारः सन्दर्शयन्निरमिमीत पुराणरत्नम् तस्मै नमो मुनिवराय पराशराय। श्री विष्णु पुराणம் அம்சம் 1 அத்தியாயம் 17 हिरण्यकशिपुविன் திக்விஜயம் மற்றும் பிரஹ்லாத சரிதம்। श्री पराशर उवाच मैत्रेय श्रूयतां सम्यक् चरितं तस्य धीमतः प्रह्लादस्य सदोद्धार चरितस्य महात्मनः। मैत्रेय श्रूयतां सम्यक् चरितं तस्य धीमतः प्रह्लादस्य सदोद्धार चरितस्य महात्मनः। दितेर्पुत्रो महावीर्यो हिरण्यकशिपुः पुरा त्रैलोक्यं वशम् आनिन्ये ब्रह्मणो वरदर्पितः। इन्द्रत्वम् अकरोत् दैत्यः स चासीत् सविता स्वयं वायुरग्निरपाम्नातः सोमश्चाभून्महासुरः। धनानाम् अधिपः सोऽभूत् स एवासीत् स्वयं यमः। यज्ञभागान् अशेषांस्तु स स्वयं बुभुजे सुरः। देवाः स्वर्गं परित्यज्य तत्रासान् मुनिसत्तम विचेरुरवनौ सर्वे बिभ्राणामानुषीं तनुम्। चित्वा त्रिभुवनं सर्वं त्रैलोक्यैश्वर्यदर्पितः उपगीयमानो गन्धर्वैः बुभुजे विषयान् प्रियान्। இதுல சில பாடங்கள்ல உத்கீயமானோ அப்படிங்கிற பாடபேதம் இருக்கு। அநாசக்தம் மகாத்மானம் हिरण्यकशिपुं तथा उपासान् चक्रिरे सर्वे सिद्धगन्धर्वपन्नगाः। अवाधयन् जगुश्चान्ये जय शब्दं तथा परे दैत्यराजस्य पुरतः चक्रुसितामुदान्विताः। तत्र प्रवृत्ताप्सरसि स्फाटिका भ्रमये सुरः पपौ पानं मुदायुक्तः प्रसादेषु मनोहरे। तस्य पुत्रो महाभागः प्रह्लादो नाम नामतः पपाड बालपाट्यानि गुरुगेहं गतोर्पगः। एकधातु सधर्मात्मा जगाम गुरुना सह पानासक्तस्य पुरतः पितुर्दैत्यपतेस्तथा। पादप्रणामावनथम् तमुत्थाप्य पिता सुतम् हिरण्यकशिपुः प्राह प्रह्लादम् अमितौजसम्। हिरण्यकशिपुरुवाच पठ्यतां भवता वत्स सारभूतं सुभाषितम् कालेनैतावता यत्ते सदोत्युक्तेन शिक्षितम्। प्रह्लाद उवाच श्रूयतां तात वक्ष्यामि सारभूतं तवाज्ञया समाहितमना भूत्वा यन्मे चेतस्यवस्थितम् अनादिमध्यान्तमजम् अवृत्तिक्षयमच्युतम् प्रणतोऽस्म्यन्तसन्तानम् सर्वकारणकारणम्। श्री पराशर उवाच एतत् निशम्य दैत्येन्द्रः सकोपो रक्तलोचनः विलोक्य तद्गुरुं प्राह स्फुरिदातर पल्लवः। हिरण्यकशिपुरुवाच ब्रह्मबन्धो किमेतत्ते विपक्षस्तुति संहितम् असारं ग्राहितो भालो माम् अवज्ञाय दुर्मते। गुरुरुवाच दैत्येश्वरन कोपस्य वशम् आगन्तुम् अर्हसि ममोपदेशजनितम् नायं वदति ते सुतः। हिरण्यकशिपुरुवाच अनुशिष्टोऽसि केनेदृक् वत्स प्रह्लाद कथ्यताम् मयोपदिष्टं नेत्येष प्रब्रवीति गुरुस्तव। प्रह्लाद उवाच
शास्ता विष्णुरशेषस्य जगतो यो हृदि स्थितः तमृते परमात्मानं तातः कखेन शास्यते। हिरण्यकशिपुरुवाच कोऽयं विष्णुः सुदुर्बुद्धे यं ब्रवीषि पुनः पुनः जगताम् ईश्वरस्येह पुरतः प्रसभं मम। प्रह्लाद उवाच न शब्दगोचरं यस्य योगित्येयं परं पदम् यतो विश्वं स्वयं विश्वं स विष्णुर्परमेश्वरः। हिरण्यकशिपुरुवाच परमेश्वर संयोज्ञ किमन्यो वयवस्थिते तथापि मर्तुकामस्त्वं प्रब्रवीषि पुनः पुनः। இதுல ததாபிக்கு பதிலா தத்தாத்ய அப்படிங்கிற பாடபேதம் இருக்கு. பிரஹ்லாத உவாச்ச न केवलं तात मम प्रजानां स ब्रह्मभूतो भवतश्च विष्णुः धाता विधाता परमेश्वरश्च प्रसीद कोपं कुरुषे किमर्थम्। हिरण्यकशिपुरुवाच प्रविष्टकोऽस्य हृदये दुर्बुद्धेरतिपापकृते एते दृशान्यसाधूनि वदत्याविष्टमानसः। प्रह्लाद उवाच न केवलं मद्हृदयं स विष्णुः आक्रम्य लोकान् अखिलात् अवस्थितः समां त्वदादींश्च पितः समस्तान् समस्तचेष्टासु युनक्ति सर्वगः। हिरण्यकशिपुरुवाच निष्कास्यताम् अयं पापः शास्यतां च गुरोर्गृहे योजितो दुर्मतिख्येन विपक्ष विषयस्तुतौ। श्रीपराशर उवाच युत्युक्तोऽसौ तथा दैत्यैर्नीतो गुरुगृहं पुनः जग्राह विद्याम् अनिशम् गुरुः शुश्रूषणोत्यतः। काले अतीतेऽपि महति प्रह्लादम् असुरेश्वरः समाहूय ब्रवीत् गाथा काचित् पुत्रक गीयताम्। प्रह्लाद उवाच यतः प्रधान पुरुषौ यतश्चैतच्चराचरम् कारणं सकलस्यास्य स नो विष्णुर्प्रसीदतु। हिरण्यकशिपुरुवाच दुरात्मा वद्यतां येष नानेनार्तोऽस्ति जीवता स्वपक्षहानि कर्तृत्वात् यः कुलङ्घारतां गतः। श्रीपराशर उवाच इत्याज्ञप्तास्ततस्तेन प्रगृहीत महायुधाः उद्यतास्तस्य नाशाय दैत्याः सदसहस्रशः। प्रह्लाद उवाच विष्णुर्शस्त्रेषु युष्मासु मयि चासौ यथा स्थितः दैत्येयास्तेन सत्येन माग्रमन्त्वायुधानि मे। இதுல யதாஸ்திதக்கு பதிலா व्यवस्थितः அப்படிங்கிற பாடபேதம் இருக்கு. श्री पराशर उवाच ततस्तैः शतयो दैत्यैः शस्त्रौघैर् आहतोऽपि सन् नावाप वेदनाम् अल्पाम् अभूच्चैव पुनर्नवः। हिरण्यकशिपुरुवाच दुर्बुद्धे विनिवर्तस्य वैरिपक्षस्तवादतः अभयं ते प्रयच्छामि माति मूढमतिर्भव। प्रह्लाद उवाच भयं भयानाम् अपहारिणि स्थिते मनस्यनन्ते मम कुत्र तिष्ठति यस्मिन् स्मृते जन्म जरान्तकाध्ये भयानि सर्वान् व्यपयान्ति तात। हिरण्यकशिपुरुवाच भो भोः सर्पा दुराचारम् येनम् अत्यन्त दुर्मतिम् विषज्वालाकुलैर्वक्त्रैः सद्यो नयत संशयम्। श्रीपराशर उवाच इत्युक्तास्ते ततः सर्पाः कुहकास्तक्षकादयः अदशन्त समस्तेषु गात्रेष्वति विशोल्भणाः सत्त्वासक्तमतिकृष्णे दक्ष्यमानो महोरगैः न विवेदात्मनो गात्रम् तत्स्मृत्याह्लाद संस्थितः। सर्पा ऊचुः
दंष्ट्राविशीर्णाम् अनयस्फुटन्ति पणेषु तापो हृदयेषु कम्पः नास्य त्वचः स्वल्पम् अपीह भिन्नम् प्रसादि दैत्येश्वर कार्यमन्यत्। हिरण्यकशिपुरुवाच हे दिग्गजा संकटदन्तमिश्रा ज्ञैतैनम् अस्मत्त्रिपुपक्ष भिन्नम् तज्झा विनाशाय भवन्ति तस्य यतारणे प्रज्वलितो हुताशः। श्रीपराशर उवाच ततः स दिग्गजैर्भालो भूभृत्शिखरसन्निभैः पतितो धरणी पृष्ठे விஷானைர்வாவபீடிதஹ. இந்த இடத்துல விஷானைர்வாவபீடிதஹ பதிலா விஷானை அப்யபீட்யத அப்படிங்கிற பாடபேதம் இருக்கு. ஸ்மரதஸ்தஸ்ய கோவிந்தம் இபதந்தா சஹஸ்ரஷஹ ஷீர்ணா வக்ஷஸ்தலம் பிராப்ய சப்ராஹத் பிதரம் ததஹ. பிரஹ்லாத உவாச்ச தந்தா கஜானாம் குலிஷாக்ரநிஷ்டுராஹ शीर्णा यधीतेन बलम् ममैतत् महाविपत्तापविनाशनोऽयम् जनार्दनानुस्मरणानुभावः. हिरण्यकशिपुरुवाच ज्वाल्यताम् असुरावह्निर् अपसर्पत दिग्गजाः वायो समेदयाग्निम् त्वम् दह्यताम् येष पापकृत्. श्रीपराशर उवाच महाकाष्ठसयच्छन्नम् असुरेन्द्र सुतं ततः प्रज्वाल्य धानवावह्निम् ततः स्वामि दोतिताः. प्रह्लाद उवाच तातैष वह्नि पवनेरितोऽपि न माम् दहत्यत्र समन्तदोहम् पश्यामि पद्मास्तरणाश्रुतानि शीतानि सर्वाणि दिशामुखानि. श्रीपराशर उवाच अत दैत्येश्वरम् प्रोचुर् भार्गवस्यात्मजाद्विजाः पुरोहिता महात्मानः साम्ना संस्तूय वाग्मिनः. पुरोहिता ऊचुः राजान्नियम्यताम् कोपो बालेऽपि तनये निजे कोपोद्धेवनिकायेषु तेषु ते सफलो यदः तथा तदैनम् भालम् ते शासितारो भयम् नृप यथा विपक्षनाशाय विनीतस्ते भविष्यति. भालत्वम् सर्वदोषाणाम् दैत्यराजास्पदम् यतः ततोऽत्र कोपम् अत्यर्थम् योक्तुम् अर्हसि नार्भगे न त्यक्ष्यति हरे पक्षम् अस्माकम् वचनाद्यति ततः कृत्याम् वदायास्य करिष्यामो निवर्तिनीम्. श्रीपराशर उवाच एवम् अभ्यर्थितस्तैस्तु दैत्यराज पुरोहितैः दैत्यै निष्कासयामास पुत्रम् पावक सञ्जयात्. ततो गुरुगृहे बालः सवसन् बालधानवान् अध्यापयामास मुहुर् उपदेशान्तरे गुरोः. प्रह्लाद उवाच श्रूयताम् परमार्थो मे दैतेयादिजात्मजाः न चान्यदैतन्मन्तव्यम् नात्र लोभाति कारणम्. जन्म बाल्यम् ततः सर्वो जन्तुर्प्राप्नोति यौवनम् अव्याहतैव भवति ततोऽनु दिवसम् जरा ततश्च मृत्युमभ्येति जन्तुर्दैत्येश्वरात्मजाः प्रत्यक्षम् दृश्यते चैतत् अस्माकम् भवताम् तथा. मृतस्य च पुनर्जन्म भवत्येतश्च नान्यथा आगमोऽयम् तथा यच्च नोपाधानम् विनोद्भवः. गर्भवासादि यावत्तु पुनर्जन्मोपपातनम् समस्तावस्तकम् तावत् दुःखम् येवावगम्यताम्. क्षुदृष्णोपशमम् तत्त्वत् सीतात्युपशमम् सुखम् मन्यते बालबुद्धित्वात् दुःखमेव हि तत्पुनः. अत्यन्तस्तिमिताङ्गानाम् व्यायामेन सुखैषिणाम्
भ्रान्ति ज्ञानावृताक्षाणाम् दुःखमेव सुखायते। क्व शरीरम् अशेषाणाम् श्लेष्मादीनाम् महाशयः क्व कान्ति शोभा सौन्दर्य रमणीयाधयो गुणाः। मांसासृक्पूय विन्मूत्र स्नायुमज्जास्ति संहतो देहे चेत् प्रीतिमान् मूढो भविता नरकेऽप्यसौ। अग्नेर्शीतेन तोयस्य तृषा भक्तस्य च क्षुधा क्रियते सुखकर्तृत्वम् तद्विलोमस्य चेतरैः। करोति हे दैत्यसुधा यावन्मात्रम् परिग्रहम् तावन्मात्रम् स एवास्य दुःखम् चेतसि यच्छति। यावतः कुरुते जन्तुः सम्बन्धान् मनसः प्रियान् तावन्तोऽस्य निकन्यन्ते हृदये शोकसङ्गवः। यद्यद्गृहे तन्मनसि यत्र तत्रैव नाशदाहोपकरणम् तस्य तत्रैव तिष्ठति। இதுல यत्रக்கு பதிலா குத்ர அப்படிங்கிற பாடபேதம் இருக்கு. நாசதாபோபகரணம் தஸ்ய தத்ரைவ திஷ்டதிக்கு பதிலா கிருதஸ் தத்ரைவ திஷ்டதி அப்படிங்கிற பாடபேதமும் இருக்கு. ஜன்மன் யத்ர மஹத் துக்கம் மிரியமானஸ்ய சாபி தத் யாதனாசு யமஸ்யோக்ரம் கர்ப்பசங்கிரமணேஷு ச கர்ப்பேஷு சுகலேஷோபி பவத்பிர் அனுமீயதே யதி தத்கத்யதாம் ஏவம் சர்வம் துக்கமயம் ஜகத்। तदेवम् अधिदुःखानाम् आस्पदेऽत्र भवार्णवे भवताम् कथ्यते सत्यम् विष्णुर्येकः परायणः। இதுல பராயணம் அப்படிங்கிற பாடபேதம் இருக்கு. மா ஜானீத வயம் பாலா தேஹி தேஹேஷு சாஸ்வதः ஜரா யௌவன ஜன்மாத்யா தர்மா தேஹஸ்ய நாத்மனः பாலோகம் தாவத் இச்சாதோ यतिष्ये श्रेयसे युवा युवाहं वार्धके प्राप्ते करिष्याम्यात्मनो हितम् वृद्धोहं मम कार्याणि समस्तानि न गोचरे किं करिष्यामि मन्दात्मा समर्थेन न यत्कृतम्। एवं दुराशया क्षिप्त मानसः पुरुषः सदा श्रेयसोऽभिमुखं याति न कदाचित् पिपासितः। बाल्ये क्रीडनकासक्ता यौवनं विषयोन्मुखाः अज्ञानयन्त्यशक्त्या च वार्धकं समुपस्थितम्। तस्मात् बाल्ये विवेकात्मा यतेतः श्रेयसे सदा बाल्य यौवन वृद्धात्यैर् देहभावैरसंयुतः। तथेतद्वो मया ज्ञातम् यदि जानीत नानृतम् ततस्मत् प्रीतये विष्णुः स्मर्यताम् बन्धमुक्तितः। प्रयासस्मरणे कोऽस्य स्मृतो यच्छति शोभनम् पापक्षयश्च भवति स्मरताम् तम् अहर्निशम्। இதுல பிரயாச ஸ்மரணே அதுக்கு பதிலா ஆயாச ஸ்மரணே அப்படிங்கிற பாடபேதம் இருக்கு. சர்வபூதஸ்திதே தஸ்மின் मतिर्मैत्री दिवानिशम् भवतां जायताम् एवं सर्वक्लेशान् प्रहस्यथ। तापद्रयेनाभिहतम् यदेतत् अखिलम् जगत् तथा सोच्येषु भूतेषु द्वेषम् प्राज्ञः करोति कः। अतपद्राणि भूतानि हीनशक्तिरहं परम् मुदम् तथापि कुर्वीत हानिर्द्वेषफलम् यतः। बद्धवैराणि भूतानि द्वेषं कुर्वन्ति चेतनः। இதுல சேத்தனஹக்கு பதிலா சேத்ததஹ அப்படிங்கிற பாடபேதமும் இருக்கு. சுஷோஷ்யான் யதி மோகேன व्याप्तानीति मनीषिणाम् एते भिन्न दृशाम् दैत्याः विकल्पा कथिता मया कृत्वाप्युपगमम् तत्र संक्षेपः श्रूयताम् मम विस्तारः सर्वभूतस्य विष्णोः सर्वमिदम् जगत् द्रष्टव्यम् आत्मवत् तस्मात् अभेदेन विचक्षणौ।
समुत्सृज्यासुरं भावं तस्मात् यूयं तथा वयं तथा यत्रं करिष्यामो यथा प्राप्स्याम निर्वृतिम् या नाग्निना न चार्केन नेन्दुना न च वायुना पर्जन्य वरुणाभ्यां वा न सिद्धैर्न च राक्षसैः न यक्षैर्न च दैत्येन्द्रैर् नोरगैर्न च किन्नरैः न मनुष्यैर्न पशुभिर् दोषैर्नैवात्मसम्भवैः ज्वराक्षिरोगातिसार प्लीहकुल्मादिकैस्तथा द्वेषे श्रिया मत्सराद्यैर्वा रागलोभादिभिक्षयम् न चान्यैर्नीयते कैश्चित् नित्यायात्यन्त निर्मला तामाप्नोत्यमलेन्यस्य केशवे हृदयं नरः असार संसार विवर्तनेषु माया ततोषं प्रसभं ब्रवीमि सर्वत्र दैत्या समतामुपैत समत्वम् आराधनम् अच्युतस्य तस्मिन् प्रसन्ने किमिहास्य लभ्यम् धर्मार्थकामैरलम् अल्पकास्ते समाश्रितात् ब्रह्मतरोर् अनन्तात् निःसंशयं प्राप्स्यत वै महत्फलम् तस्मिन् प्रसन्ने किमिहास्य लभ्यम् धर्मार्थकामैरलम् अल्पकास्ते समाश्रितात् ब्रह्मतरोर् अनन्तात् निःसंशयं प्राप्स्यत वै महत्फलम् इति श्री विष्णुपुराणे प्रथम अंशे प्रह्लादानुचरितं नाम शब्ददशोऽध्यायः। सर्वत्र गोविन्द नाम संकीर्तनम्। गोविन्द गोविन्द। श्री हर्ये नमः। कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः। श्रीमते निगमान्त महादेशिकाय नमः।